ॐ श्री गणेशाय नमः। श्री सन्तोषे मातुर् अष्टोत्तरशतनामस्तोत्रम्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदसंस्तुत्या समानादिकवर्जिता अकारादिक्षकारान्ता आद्यान्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणाकार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुडभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीवना जीव्या जीवलोकसुखङ्करी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्यलब्धा पुरुजनाश्रिता भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवसुतोद्भवा मतिर्दान्तिः कृतिः कीर्तिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरप्रीता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च साम्भवी शम्भुलालिता शल्यादिदोषहन्त्रे च समाधिगुणसेविता विघ्नहन्त्रे विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधि श्रीसा श्रितमानशतो सदा सिद्धिबुद्धिसुधा सेव्या सिद्धिबुद्धिहितप्रदा क्षमारूपा क्षमाधारा क्षान्तिः शान्तिः शिवङ्करी फलश्रुतिः सन्तोषि मातुरित्येवं पुण्यम् अष्टोत्तरं शतम् गदितं लोककल्याण दायकं सौख्यवर्धनम् शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोगमैश्वर्यं सर्वकामानमाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदसंस्तुत्या समानादिकवर्जिता अकारादिक्षकारान्ता आद्यान्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणाकार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुडभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीवना जीव्या जीवलोकसुखङ्करी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी। पुण्या पुण्यप्रदा पुण्यलब्धा पुरुजनाश्रिता। भवा भवानी भव्यस्था भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवसुतोद्भवा। मतिर्दान्तिः कृतिः कीर्तिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरप्रीता मथुरा नाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च साम्भवी शम्भुलालिता। शल्यादिदोषहन्त्रे च समाधिगुणसेविता। विघ्नहन्त्रे विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधि श्रीसा श्रितमानशतो सदा। सिद्धिबुद्धिसुधा सेव्या सिद्धिबुद्धिहितप्रदा। क्षमारूपा क्षमाधारा क्षान्तिः शान्तिः शिवङ्करी। फलश्रुतिः सन्तोषि मातुरित्येवं पुण्यम् अष्टोत्तरं शतम्। गदितं लोककल्याण दायकं सौख्यवर्धनम्। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ। आरोग्यं भोगमैश्वर्यं सर्वकामानमाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी। सामादिवेदसंस्तुत्या समानादिकवर्जिता। अकारादिक्षकारान्ता आद्यान्तरहिताङ्गना। अम्लानवदनाम्लेनाम्लायमानमुखाम्बुजा। करुणाकारणा कार्या काशीक्षेत्रविराजिता। कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी। कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा। गुणत्रयस्वरूपार्या कुडभक्तगणार्चिता। गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया। गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी। जया जयप्रदा जप्या जननी जन्मवर्जिता। जीविता जीवना जीव्या जीवलोकसुखङ्करी। नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी। पुण्या पुण्यप्रदा पुण्यलब्धा पुरुजनाश्रिता। भवा भवानी भव्यस्था भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवसुतोद्भवा। मतिर्दान्तिः कृतिः कीर्तिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरप्रीता मथुरा नाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च साम्भवी शम्भुलालिता। शल्यादिदोषहन्त्रे च समाधिगुणसेविता। विघ्नहन्त्रे विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधि श्रीसा श्रितमानशतो सदा। सिद्धिबुद्धिसुधा सेव्या सिद्धिबुद्धिहितप्रदा। क्षमारूपा क्षमाधारा क्षान्तिः शान्तिः शिवङ्करी। फलश्रुतिः सन्तोषि मातुरित्येवं पुण्यम् अष्टोत्तरं शतम्। गदितं लोककल्याण दायकं सौख्यवर्धनम्। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोगमैश्वर्यं सर्वकामानमाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदसंस्तुत्या समानादिकवर्जिता। अकारादिक्षकारान्ता आद्यान्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा। करुणाकारणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी। कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुडभक्तगणार्चिता। गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी। जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीवना जीव्या जीवलोकसुखङ्करी। नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्यलब्धा पुरुजनाश्रिता। भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवसुतोद्भवा मतिर्दान्तिः कृतिः कीर्तिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरप्रीता मथुरा नाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च सांभवी शम्भुलालिता शल्यादिदोषहन्त्रे च समाधिगुणसेविता। विघ्नहन्त्रे विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधि श्रीसा श्रितमानशतो सदा सिद्धिबुद्धिसुधा सेव्या सिद्धिबुद्धिहितप्रदा। क्षमारूपा क्षमाधारा क्षान्तिः शान्तिः शिवङ्करी। फलश्रुतिः सन्तोषि मातुरित्येवं पुण्यम् अष्टोत्तरं शतम्। गदितं लोककल्याण दायकं सौख्यवर्धनम्। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोगमैश्वर्यं सर्वकामानमाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदसंस्तुत्या समानादिकवर्जिता। अकारादिक्षकारान्ता आद्यान्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा। करुणाकारणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी। कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुडभक्तगणार्चिता। गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया। गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी। जया जयप्रदा जप्या जननी जन्मवर्जिता। जीविता जीवना जीव्या जीवलोकसुखङ्करी। नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी। पुण्या पुण्यप्रदा पुण्यलब्धा पुरुजनाश्रिता। भवा भवानी भव्यस्था भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवसुतोद्भवा। मतिर्दान्तिः कृतिः कीर्तिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरप्रीता मथुरा नाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च सांभवी शम्भुलालिता। शल्यादिदोषहन्त्रे च समाधिगुणसेविता। विघ्नहन्त्रे विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधि श्रीसा श्रितमानशतो सदा। सिद्धिबुद्धिसुधा सेव्या सिद्धिबुद्धिहितप्रदा। क्षमारूपा क्षमाधारा क्षान्तिः शान्तिः शिवङ्करी। फलश्रुतिः सन्तोषि मातुरित्येवं पुण्यम् अष्टोत्तरं शतम्। गदितं लोककल्याण दायकं सौख्यवर्धनम्। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ। आरोग्यं भोगमैश्वर्यं सर्वकामानमाप्नुयात्।